श्री गणेशाय नमः। ॐ वक्रतुण्ड महाकाय सूर्यकोटि समप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। ॐ गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। ॐ सरस्वती नमस्तुभ्यं वरदे कामरूपिणीं विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। ॐ सर्वबाधा विनिर्मुक्तो धनधान्य सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ॐ सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तुते। ॐ वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम्। ॐ राम रामेति रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने। ॐ मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। ॐ दीपज्योतिः परब्रह्म दीपज्योतिर्जनार्दनः दीपो हरतु मे पापं दीपज्योतिर्नमोऽस्तुते। ॐ शुभं करोति कल्याणं आरोग्यं धनसम्पदा शत्रुबुद्धिविनाशाय दीपज्योति नमोऽस्तुते। ॐ सर्वेऽपि सुखिनः सन्तु सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। ॐ अस्तो मा सद्गमय तमसो मा ज्योतिर्गमय मृत्युर्मा अमृतं गमय। ॐ शान्तिः शान्तिः शान्तिः। श्री गणेशाय नमः। ॐ वासुदेवं ऋषिकेशं वामनं जलशायिनं जनार्दनं हरिं कृष्णं श्रीवक्षं गरुडध्वजं वाराहं पुण्डरीकाक्षं नृसिंहं नरकान्तकम् अव्यक्तं शाश्वतं विष्णुं अनन्तं अजमव्ययं नारायणं गदाध्यक्षं गोविन्दं कीर्तिभाजनं गोवर्धनोद्धरं देवं भूधरं भुवनेश्वरं वेत्तारं यज्ञपुरुषं यज्ञेशं यज्ञवाहनं चक्रपाणिं गदापाणिं शङ्खपाणिं नरोत्तमं वैकुण्ठं दुष्टदमनं भूगर्भं पीतवाससं त्रिविक्रमं त्रिकालज्ञं त्रिमूर्तिं नन्दकेश्वरं रामं रामं हयग्रीवं भीमं रुद्रं भवोद्भवं श्रीपतिं श्रीधरं श्रीशं मङ्गलं मङ्गलायुधं दामोदरं दमोपेतं केशवं केशिसूदनं वरेण्यं वरदं विष्णुं मानदं वासुदेवजं हिरण्यरेतसं दीप्तं पुराणं पुरुषोत्तमं सकलं निष्कलं शुद्धं निर्गुणं गुणशाश्वतं हिरण्यतनुसङ्काशं सूर्यायुतसमप्रभं मेघश्यामं चतुर्बाहुं कुशलं कमलेक्षणं ज्योतिरूपमरूपं च स्वरूपं रूपसंस्थितं सर्वज्ञं सर्वरूपस्थं सर्वेशं सर्वतोमुखं ज्ञानं कूटस्थमचलं धानन्दं परमं प्रभुं योगीशं योगनिष्णातं योगिसंयोगरूपिणम् ईश्वरं सर्वभूतानां वन्दे भूतमयं प्रभुम् इति नामशतं दिव्यं वैष्णवं खलु पापहं व्यासेन कथितं पूर्वं सर्वपापप्रणाशनं यः पठेत् प्रातरुत्थाय स भवेत् वैष्णवो नरः सर्वपापविशुद्धात्मा विष्णुसायुज्यमाप्नुयात् चान्द्रायणसहस्राणि कन्यादानशतानि च गवां लक्षसहस्राणि मुक्तिभागी भवेन्नरः अश्वमेधायुतं पुण्यं फलं प्राप्नोति मानवः। श्री गणेशाय नमः। ॐ तस्दिति निर्देशं जगज्जन्मादिकारणं अनन्तकल्याणगुणं वन्दे श्रीवेङ्कटेश्वरं नतामरशिरोरत्नं श्रीयुत श्रीपदाम्बुजं प्रावृषेण घनश्यामं वन्दे श्रीवेङ्कटेश्वरं मोहादिषडरिव्यूह गृहकुलमहार्णवे मज्जतां तरणिं नृणां वन्दे श्रीवेङ्कटेश्वरं नाथं त्रिजगताम् एकं साधुरक्षणदीक्षितं श्री
शेषशैलमध्यस्थं वन्दे श्रीवेङ्कटेश्वरं राजद्राजीवपत्र श्रीमदलोचनमोचनं मन्दहासलसद्वक्त्रं वन्दे श्रीवेङ्कटेश्वरं यन्मुखेन्दुस्मितज्योत्स्ना भूयसीं तमसां ततिं विधुनोति प्रपन्नानां वन्दे श्रीवेङ्कटेश्वरं नान्तस्य कस्यचिद्वाक्यं शब्दस्यानन्यवाचिनः ब्रह्मरुद्रेन्द्रजनकं वन्दे श्रीवेङ्कटेश्वरं यद्वक्षस्थलमध्यस्य भाति श्रीरणपायिनी तडिल्लेखे वा भ्रामध्ये वन्दे श्रीवेङ्कटेश्वरं वेङ्कटेशाष्टकमिदं नरकण्ठीरवोदितं इह पठेत् सततं भक्त्या तस्मै विष्णुः प्रसीदति।